श्रीगणेशाय नमः। अथ श्री कालरात्रि स्तोत्रम्। या देवी सर्वभूतेषु कालरात्रिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। एकवेणी जपाकर्ण पुरा नग्नाखरा स्थिता, लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यङ्गशरीरिणी, वामपादोल्लसल्लोह लताकण्टकभूषणा, वर्धन्मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी, करालवदनां घोरां मुक्तकेशीं चतुर्भुजां, कालरात्रिं करालीं च विद्युन्मालाविभूषितां, दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम्, अभयं वरदां चैव दक्षिणोर्ध्वाधः पाणिकां, महामेघप्रभां श्यामां तथा च गर्दभारूढां, घोरदंष्ट्राकरालास्यां पीनोन्नतपयोधरां, सुखप्रसन्नवदनां स्मेराननसरोरुहाम्। एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां। ह्रीं कालरात्रिः श्रीं कराली च क्लीं कल्याणी कलावती, कालमाता कलिदर्पघ्नी कपदींसकृपन्विता, कामबीजजपानन्दा कामबीजस्वरूपिणी, कुमतिघ्नी कुलीनार्ति नाशिनी कुलकामिनी, क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी, कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीं कालरात्रिः, ललाटं सततं पातु दुष्टग्रहनिवारिणी, रसनां पातु कौमारी भैरवी चक्षुषी मम, कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी, वर्जितानि तु स्थानानि यानि च कवचेन हि, तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। काली काली महाकाली कालिके पापहारिणी, धर्ममोक्षप्रदे देवी गुह्यकाली नमोऽस्तुते। संग्रामे विजयं देहि धनं देहि सदा गृहे, धर्मकामार्थसम्पत्तिं देहि काली नमोऽस्तुते। उल्कामुखी ललज्जिह्वे घोररावे भगप्रिये, श्मशानवासिनी प्रेते शवमांसप्रिये नघे, अरण्यचारिणी शिवे कुलद्रव्यमयीश्वरी, प्रसन्ना भव देवेशी भक्तस्य मम कालिके। शुभानि सन्तु कौलानां नश्यन्तु द्वेषकारकाः, निन्दाकराक्षयं पान्तु ये च हास्यप्रकुर्वते, ये द्विषन्ति जुगुप्सन्ते ये निन्दन्ति हसन्ति ये सूयन्ते च शङ्कन्ते मिथ्येति प्रवदन्ति ये, ते डाकिनी मुखे यान्तु सदारसुतबान्धवाः,
पिबत्वं शोणितं तस्य चामुण्डामाशमत्तु च आस्थीनि चर्वयन्त्वस्य योगिनी भैरवी गणाः या निन्दागमतन्त्रादौ या शक्तिषु कुलेषु या कुलमार्गेषु या निन्दा सा निन्दा तव कालिके त्वन्निन्दाकारिणां शास्त्री त्वमेव परमेश्वरी न वेदं न तपोदानं नोपवासादिकं व्रतं चान्द्रायणादिकृच्छं च न किञ्चित् मानयाम्यहम् किन्तु त्वच्चरणाम्भोज सेवां जाने शिवाज्ञया त्वदर्चा कुर्वतो देवी निन्दापि सफला मम राज्यं तस्य प्रतिष्ठा च लक्ष्मीस्तस्य सदा स्थिरा तस्य प्रभुत्वं सामर्थ्यं यस्य त्वं मस्तकोपरि धन्योऽहं कृतकृत्योऽहं सफलं जीवितं मम यस्य त्वच्चरणद्वन्द्वे मनो निविशते सदा दैत्याः विनाशमायान्तु क्षयं यान्तु च दानवाः नश्यन्तु प्रेतकूष्माण्डा राक्षसा असुरास्तथा पिशाचभूतवेतालां क्षेत्रपाला विनायकाः गुह्यकाः घोणकाश्चैव विलीयन्ता सहस्रधा भारुण्डा जम्भकाः स्कान्दाः प्रथमाः पितरस्तथा योगिन्यो मातरश्चापि डाकिन्यः पूतनास्तथा भस्मीभवन्तु सपदि त्वत्प्रसादात् सुरेश्वरी दिवाचरा रात्रिचरा ये च सन्ध्याचरा अपि शाखाचरा वनचराः कन्दरा शैलचारिणः द्वेष्टारो ये जलचरा गुहाबिलचरा अपि स्मरणादेव ते सर्वे खण्डखण्डा भवन्तु ते सर्पानागा यातु धाना दस्युमायाविनस्तथा हिंसका विदिशो निन्दा कराये कुलदूषकाः मारणोच्चाटनोन्मूल द्वेषमोहनकारकाः कृत्याभिचारकर्तारः कौलविश्वासघातकाः त्वत्प्रसादाज्जगद्धात्री निधनं यान्तु तेऽखिलाः नवग्रहा सतिथयो नक्षत्राणि च राशयः सङ्क्रान्तयोऽब्दामासाश्च ऋतवो द्वे तथायने कलाकाष्ठामुहूर्ताश्च पक्षाहोरात्रयस्तथा मन्वन्तराणि कल्पाश्च युगानि युगसन्धयः देवलाकाः लोकपालाः पितरो वह्नयस्तथा अध्वरा निधयो वेदाः पुराणागमसंहिता एते मया कीर्तिता ये चान्येनानुकीर्तिताः आज्ञया गुह्यकाल्यास्ते मम कुर्वन्तु मङ्गलं भवन्तु सर्वदा सौम्याः सर्वकालं सुखावहाः आरोग्यं सर्वदा मेस्तु युद्धे चैवापराजयः दुःखहानिः सदैवास्तां विघ्ननाशः पदे पदे अकालमृत्युदारिद्र्यं
बन्धनं नृपतेर्भयं गुह्यकाल्याः प्रसादेन न कदापि भवेन्मम सत्त्वेन्द्रियाणि सुस्थानि शान्तिः कुशलमस्तु मे वाञ्छाप्तिर्मनसः सौख्यं कल्याणं सुप्रजास्तथा बलं विक्तं यशः कान्ति वृद्धिर्विद्या महोदयः दीर्घायुर्प्रधृष्यत्वं वीर्यं सामर्थ्यमेव च विनाशो द्वेषकर्तॄणां कौलिकानां महोन्नतिः जायतां शान्तिपाठेन कुलवर्त्मधृतात्मनां श्रीकालरात्रि देव्यार्पणमस्तु। या देवी सर्वभूतेषु कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। एकवेणी जपाकर्ण पुरानग्नाखरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यङ्गशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वरधन्मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालीं च विद्युन्मालाविभूषितां दिव्यलोहवज्रखड्ग वामाधोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोर्ध्वाधः पाणिकां महामेघप्रभां श्यामां तथा च गर्दभारूढां घोरदंष्ट्राकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदनां स्मेराननसरोरुहाम् एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रिः श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कपदींसकृपन्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनार्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादौ श्रीं कालरात्रिः ललाटं सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषी मम कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी वर्जितानि तु स्थानानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी काली काली महाकाली कालिके पापहारिणी धर्ममोक्षप्रदे देवी गुह्यकाली नमोऽस्तुते संग्रामे विजयं देहि धनं देहि सदा गृहे धर्मकामार्थसम्पत्तिं देहि काली नमोऽस्तुते उल्कामुखी ललज्जिह्वे घोररावे भगप्रिये श्मशानवासिनी प्रेते शवमांसप्रिये नघे
अरण्यचारिणी शिवे कुलद्रव्यमयीश्वरी प्रसन्ना भव देवेशी भक्तस्य मम कालिके शुभानि सन्तु कौलानां नश्यन्तु द्वेषकारकाः निन्दाकराक्षयं पान्तु ये च हास्यप्रकुर्वते ये द्विषन्ति जुगुप्सन्ते ये निन्दन्ति हसन्ति ये सूयन्ते च शङ्कन्ते मिथ्येति प्रवदन्ति ये ते डाकिनी मुखे यान्तु सदारसुतबान्धवाः पिबत्वं शोणितं तस्य चामुण्डामाशमत्तु च आस्थीनि चर्वयन्त्वस्य योगिनी भैरवीगणाः या निन्दागमतन्त्रादौ या शक्तिषु कुलेषु या कुलमार्गेषु या निन्दा सा निन्दा तव कालिके त्वन्निन्दाकारिणां शास्त्री त्वमेव परमेश्वरी न वेदं न तपोदानं नोपवासादिकं व्रतं चान्द्रायणादिकृच्छं च न किञ्चित् मानयाम्यहं किन्तु त्वच्चरणाम्भोज सेवां जाने शिवाज्ञया त्वदर्चा कुर्वतो देवी निन्दापि सफला मम राज्यं तस्य प्रतिष्ठा च लक्ष्मीस्तस्य सदा स्थिरा तस्य प्रभुत्वं सामर्थ्यं यस्य त्वं मस्तकोपरि धन्योऽहं कृतकृत्योऽहं सफलं जीवितं मम यस्य त्वच्चरणद्वन्द्वे मनो निविशते सदा दैत्याः विनाशमायान्तु क्षयं यान्तु च दानवाः नश्यन्तु प्रेतकूष्माण्डा राक्षसा असुरास्तथा पिशाचभूतवेतालां क्षेत्रपाला विनायकाः गुह्यकाः घोणकाश्चैव विलीयन्ता सहस्रधा भारुण्डा जम्भकाः स्कान्दाः प्रथमाः पितरस्तथा योगिन्यो मातरश्चापि डाकिन्यः पूतनास्तथा भस्मीभवन्तु सपदि त्वत्प्रसादात् सुरेश्वरी दिवाचरा रात्रिचरा ये च सन्ध्याचरा अपि शाखाचरा वनचराः कन्दरा शैलचारिणः द्वेष्टारु ये जलचरा गुहाबिलचरा अपि स्मरणादेव ते सर्वे खण्डखण्डा भवन्तु ते सर्पानागा यातु धाना दस्युमायाविनस्तथा हिंसका विदिशो निन्दा कराये कुलदूषकाः मारणोच्चाटनोन्मूल द्वेषमोहनकारकाः कृत्याभिचारकर्तारः कौलविश्वासघातकाः त्वत्प्रसादाज्जगद्धात्री निधनं यान्तु तेऽखिलाः नवग्रहा सतिथयो नक्षत्राणि च राशयः सङ्क्रान्तयोऽब्दामासाश्च ऋतवो द्वे तथायने कलाकाष्ठामुहूर्ताश्च पक्षाहोरात्रयस्तथा मन्वन्तराणि कल्पाश्च युगानि युगसन्धयः देवलाकाः लोकपालाः पितरो वह्नयस्तथा
अध्वरा निधयो वेदाः पुराणागमसंहिता एते मया कीर्तिता ये चान्येनानुकीर्तिताः आज्ञया गुह्यकाल्यास्ते मम कुर्वन्तु मङ्गलम् भवन्तु सर्वदा सौम्याः सर्वकालं सुखावहाः आरोग्यं सर्वदा मेस्तु युद्धे चैवापराजयः दुःखहानिः सदैवास्तां विघ्ननाशः पदे पदे अकालमृत्युदारिद्र्यं बन्धनं नृपतेर्भयं गुह्यकाल्याः प्रसादेन न कदापि भवेन्मम सत्त्वेन्द्रियाणि सुस्थानि शान्तिः कुशलमस्तु मे वाञ्छाप्तिर्मनसः सौख्यं कल्याणं सुप्रजास्तथा बलं विक्तं यशः कान्ति वृद्धिर्विद्यामहोदयः दीर्घायुर्प्रधृष्यत्वं वीर्यं सामर्थ्यमेव च विनाशो द्वेषकर्तॄणां कौलिकानां महोन्नतिः जायतां शान्तिपाठेन कुलवर्त्मधृतात्मनां श्रीकालरात्रि देव्यार्पणमस्तु। या देवी सर्वभूतेषु कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। एकवेणी जपाकर्ण पुरानग्नाखरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यङ्गशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वरधन्मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालीं च विद्युन्मालाविभूषितां दिव्यलोहवज्रखड्ग वामाधोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोर्ध्वाधः पाणिकां महामेघप्रभां श्यामां तथा च गर्दभारूढां घोरदंष्ट्राकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदनां स्मेराननसरोरुहाम् एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रिः श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कपदींसकृपन्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनार्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादौ श्रीं कालरात्रिः ललाटं सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषी मम कटौ पृष्ठे महेशानि कर्णौ शङ्करभामिनी वर्जितानि तु स्थानानि यानि च कवचेन हि तानि सर्वाणि मे देवी
सततं पातु स्तम्भिनी। काली काली महाकाली कालिके पापहारिणी धर्म मोक्ष प्रदे देवी गुह्यकाली नमोस्तुते। संग्रामे विजयं देहि धनं देहि सदा गृहे धर्म कामार्थ संपत्तिं देहि काली नमोस्तुते। उल्कामुखी ललज्जिह्वे घोररावे भगप्रिये श्मशानवासिनी प्रेते शवमांसप्रिये नघे अरण्यचारिणी शिवे कुलद्रव्यमयीश्वरी प्रसन्ना भव देवेशी भक्तस्य मम कालिके। शुभानि सन्तु कौलानां नश्यन्तु द्वेषकारकाः निन्दाकराक्षयं पान्तु ये च हास्यप्रकुर्वते। ये द्विषन्ति जुगुप्सन्ते ये निन्दन्ति हसन्ति ये सूयन्ते च शङ्कन्ते मिथ्येति प्रवदन्ति ये ते डाकिनी मुखे यान्तु सदारसुतबान्धवाः। पिबत्वं शोणितं तस्य चामुण्डामाशमत्तु च आस्थीनि चर्वयन्त्वस्य योगिनी भैरवी गणाः। या निन्दागमतन्त्रादौ या शक्तिषु कुलेषु या कुलमार्गेषु या निन्दा सा निन्दा तव कालिके। त्वन्निन्दाकारिणां शास्त्री त्वमेव परमेश्वरी। न वेदं न तपोदानं नोपवासादिकं व्रतं चान्द्रायणादिकृच्छं च न किञ्चित् मानयाम्यहम्। किन्तु त्वच्चरणाम्भोज सेवां जाने शिवाज्ञया। त्वदर्चा कुर्वतो देवी निन्दापि सफला मम। राज्यं तस्य प्रतिष्ठा च लक्ष्मीस्तस्य सदा स्थिरा। तस्य प्रभुत्वं सामर्थ्यं यस्य त्वं मस्तकोपरि। धन्योऽहं कृतकृत्योऽहं सफलं जीवितं मम। यस्य त्वच्चरणद्वन्द्वे मनो निविशते सदा। दैत्याः विनाशमायान्तु क्षयं यान्तु च दानवाः। नश्यन्तु प्रेतकूष्माण्डा राक्षसा असुरास्तथा। पिशाचभूतवेतालां क्षेत्रपाला विनायकाः गुह्यकाः घोणकाश्चैव विलीयन्ता सहस्रधा। भारुण्डा जम्भकाः स्कान्दाः प्रथमाः पितरस्तथा। योगिन्यो मातरश्चापि डाकिन्यः पूतनास्तथा। भस्मीभवन्तु सपदि त्वत्प्रसादात् सुरेश्वरी। दिवाचरा रात्रिचरा ये च सन्ध्याचरा अपि। शाखाचरा वनचराः कन्दरा शैलचारिणः। द्वेष्टारो ये जलचरा गुहाबिलचरा अपि। स्मरणादेव ते सर्वे खण्डखण्डा भवन्तु ते। सर्पानागा यातु धाना दस्युमायाविनस्तथा। हिंसका विदिशो निन्दा कराये कुलदूषकाः। मारणोच्चाटनोन्मूल द्वेषमोहनकारकाः। कृत्याभिचारकर्तारः
कौलविश्वासघातकाः त्वत्प्रसादाज्जगद्धात्री निधनं यान्तु तेऽखिलाः नवग्रहा सतिथयो नक्षत्राणि च राशयः सङ्क्रान्तयोऽब्दामासाश्च ऋतवो द्वे तथायने कलाकाष्ठामुहूर्ताश्च पक्षाहोरात्रयस्तथा मन्वन्तराणि कल्पाश्च युगानि युगसन्धयः देवलाकाः लोकपालाः पितरो वह्नयस्तथा अध्वरा निधयो वेदाः पुराणागमसंहिता एते मया कीर्तिता ये चान्येनानुकीर्तिताः आज्ञया गुह्यकाल्यास्ते मम कुर्वन्तु मङ्गलम् भवन्तु सर्वदा सौम्याः सर्वकालं सुखावहाः आरोग्यं सर्वदा मेस्तु युद्धे चैवापराजयः दुःखहानिः सदैवास्तां विघ्ननाशः पदे पदे अकालमृत्युदारिद्र्यं बन्धनं नृपतेर्भयं गुह्यकाल्याः प्रसादेन न कदापि भवेन्मम सत्त्वेन्द्रियाणि सुस्थानि शान्तिः कुशलमस्तु मे वाञ्छाप्तिर्मनसः सौख्यं कल्याणं सुप्रजास्तथा बलं विक्तं यशः कान्ति वृद्धिर्विद्यामहोदयः दीर्घायुर्प्रधृष्यत्वं वीर्यं सामर्थ्यमेव च विनाशो द्वेषकर्तॄणां कौलिकानां महोन्नतिः जायतां शान्तिपाठेन कुलवर्त्मधृतात्मनां श्रीकालरात्रि देव्यार्पणमस्तु। या देवी सर्वभूतेषु कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। एकवेणी जपाकर्ण पुरानग्नाखरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यङ्गशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वरधन्मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालीं च विद्युन्मालाविभूषितां दिव्यलोहवज्रखड्ग वामाधोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोर्ध्वाधः पाणिकां महामेघप्रभां श्यामां तथा च गर्दभारूढां घोरदंष्ट्राकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदनां स्मेराननसरोरुहाम् एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रिः श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कपदींसकृपन्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनार्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी
कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीं कालरात्रिः। ललाटं सततं पातु दुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषी मम। कटौ पृष्ठे महेशानि कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानानि यानि च कवचेन हि। तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। काली काली महाकाली कालिके पापहारिणी। धर्ममोक्षप्रदे देवी गुह्यकाली नमोऽस्तुते। संग्रामे विजयं देहि धनं देहि सदा गृहे। धर्मकामार्थसम्पत्तिं देहि काली नमोऽस्तुते। उल्कामुखी ललज्जिह्वे घोररावे भगप्रिये। श्मशानवासिनी प्रेते शवमांसप्रिये नघे। अरण्यचारिणी शिवे कुलद्रव्यमयीश्वरी। प्रसन्ना भव देवेशी भक्तस्य मम कालिके। शुभानि सन्तु कौलानां नश्यन्तु द्वेषकारकाः। निन्दाकराक्षयं पान्तु ये च हास्यप्रकुर्वते। ये द्विषन्ति जुगुप्सन्ते ये निन्दन्ति हसन्ति ये सूयन्ते च शङ्कन्ते मिथ्येति प्रवदन्ति ये। ते डाकिनी मुखे यान्तु सदारसुतबान्धवाः। पिबत्वं शोणितं तस्य चामुण्डामाशमत्तु च। आस्थीनि चर्वयन्त्वस्य योगिनी भैरवी गणाः। या निन्दागमतन्त्रादौ या शक्तिषु कुलेषु या। कुलमार्गेषु या निन्दा सा निन्दा तव कालिके। त्वन्निन्दाकारिणां शास्त्री त्वमेव परमेश्वरी। न वेदं न तपोदानं नोपवासादिकं व्रतं। चान्द्रायणादिकृच्छं च न किञ्चित् मानयाम्यहम्। किन्तु त्वच्चरणाम्भोज सेवां जाने शिवाज्ञया। त्वदर्चा कुर्वतो देवी निन्दापि सफला मम। राज्यं तस्य प्रतिष्ठा च लक्ष्मीस्तस्य सदा स्थिरा। तस्य प्रभुत्वं सामर्थ्यं यस्य त्वं मस्तकोपरि। धन्योऽहं कृतकृत्योऽहं सफलं जीवितं मम। यस्य त्वच्चरणद्वन्द्वे मनो निविशते सदा। दैत्याः विनाशमायान्तु क्षयं यान्तु च दानवाः। नश्यन्तु प्रेतकूष्माण्डा राक्षसा असुरास्तथा। पिशाचभूतवेतालां क्षेत्रपाला विनायकाः। गुह्यकाः घोणकाश्चैव विलीयन्ता सहस्रधा। भारुण्डा जम्भकाः स्कान्दाः प्रथमाः पितरस्तथा। योगिन्यो मातरश्चापि डाकिन्यः पूतनास्तथा। भस्मीभवन्तु सपदि त्वत्प्रसादात् सुरेश्वरी। दिवाचरा रात्रिचरा
ये च सन्ध्याचरा अपि शाखाचरा वनचराः कन्दरा शैलचारिणः द्वेष्टारो ये जलचरा गुहाबिलचरा अपि स्मरणादेव ते सर्वे खण्डखण्डा भवन्तु ते सर्पानागा यातुधाना दस्युमायाविनस्तथा हिंसका विदिशो निन्दा कराये कुलदूषकाः मारणोच्चाटनोन्मूलो द्वेषमोहनकारकाः कृत्याभिचारकर्तारः कौलविश्वासघातकाः त्वत्प्रसादाज्जगद्धात्री निधनं यान्तु तेऽखिलाः नवग्रहा सतिथयो नक्षत्राणि च राशयः सङ्क्रान्तयोऽब्दामासाश्च ऋतवो द्वे तथायने कलाकाष्ठामुहूर्ताश्च पक्षाहोरात्रयस्तथा मन्वन्तराणि कल्पाश्च युगानि युगसन्धयः देवलाकाः लोकपालाः पितरो वह्नयस्तथा अध्वरा निधयो वेदाः पुराणागमसंहिता एते मया कीर्तिता ये चान्येनानुकीर्तिताः आज्ञया गुह्यकाल्यास्ते मम कुर्वन्तु मङ्गलम् भवन्तु सर्वदा सौम्याः सर्वकालं सुखावहाः आरोग्यं सर्वदा मेस्तु युद्धे चैवापराजयः दुःखहानिः सदैवास्तां विघ्ननाशः पदे पदे अकालमृत्युदारिद्र्यं बन्धनं नृपतेर्भयं गुह्यकाल्याः प्रसादेन न कदापि भवेन्मम सत्त्वेन्द्रियाणि सुस्थानि शान्तिः कुशलमस्तु मे वाञ्छाप्तिर्मनसः सौख्यं कल्याणं सुप्रजास्तथा बलं विक्तं यशः कान्ति वृद्धिर्विद्यामहोदयः दीर्घायुर्प्रधृष्यत्वं वीर्यं सामर्थ्यमेव च विनाशो द्वेषकर्तॄणां कौलिकानां महोन्नतिः जायतां शान्तिपाठेन कुलवर्त्मधृतात्मनां श्रीकालरात्रि देव्यार्पणमस्तु। या देवी सर्वभूतेषु कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। एकवेणी जपाकर्ण पुरा नग्नाखरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यङ्गशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वरधन्मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालीं च विद्युन्मालाविभूषितां दिव्यलोहवज्रखड्ग वामाधोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोर्ध्वाधः पाणिकां महामेघप्रभां श्यामां तथा च गर्दभारूढां घोरदंष्ट्राकरालास्यां पीनोन्नतपयोधरां
सुखप्रसन्नवदनां स्मेराननसरोरुहाम् एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रिः श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कपदींसकृपन्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनार्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादौ श्रीं कालरात्रिः ललाटं सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषी मम कटौ पृष्ठे महेशानि कर्णौ शङ्करभामिनी वर्जितानि तु स्थानानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी काली काली महाकाली कालिके पापहारिणी धर्ममोक्षप्रदे देवी गुह्यकाली नमोऽस्तुते संग्रामे विजयं देहि धनं देहि सदा गृहे धर्मकामार्थसम्पत्तिं देहि काली नमोऽस्तुते उल्कामुखी ललज्जिह्वे घोररावे भगप्रिये श्मशानवासिनी प्रेते शवमांसप्रिये नघे अरण्यचारिणी शिवे कुलद्रव्यमयीश्वरी प्रसन्ना भव देवेशी भक्तस्य मम कालिके शुभानि सन्तु कौलानां नश्यन्तु द्वेषकारकाः निन्दाकराक्षयं पान्तु ये च हास्यप्रकुर्वते ये द्विषन्ति जुगुप्सन्ते ये निन्दन्ति हसन्ति ये सूयन्ते च शङ्कन्ते मिथ्येति प्रवदन्ति ये ते डाकिनी मुखे यान्तु सदारसुतबान्धवाः पिबत्वं शोणितं तस्य चामुण्डामाशमत्तु च आस्थीनि चर्वयन्त्वस्य योगिनी भैरवी गणाः या निन्दागमतन्त्रादौ या शक्तिषु कुलेषु या कुलमार्गेषु या निन्दा सा निन्दा तव कालिके त्वन्निन्दाकारिणां शास्त्री त्वमेव परमेश्वरी न वेदं न तपोदानं नोपवासादिकं व्रतं चान्द्रायणादिकृच्छं च न किञ्चित् मानयाम्यहं किन्तु त्वच्चरणाम्भोज सेवां जाने शिवाज्ञया त्वदर्चा कुर्वतो देवी निन्दापि सफला मम राज्यं तस्य प्रतिष्ठा च लक्ष्मीस्तस्य सदा स्थिरा तस्य प्रभुत्वं सामर्थ्यं यस्य त्वं मस्तकोपरि धन्योऽहं कृतकृत्योऽहं सफलं जीवितं मम यस्य त्वच्चरणद्वन्द्वे मनो निविशते सदा दैत्याः विनाशमायान्तु
क्षयं यान्तु च दानवाः नश्यन्तु प्रेतकूष्माण्डा राक्षसा असुरास्तथा पिशाचभूतवेतालां क्षेत्रपाला विनायकाः गुह्यकाः घोणकाश्चैव विलीयन्ता सहस्रधा भारुण्डा जम्भकाः स्कान्दाः प्रथमाः पितरस्तथा योगिन्यो मातरश्चापि डाकिन्यः पूतनास्तथा भस्मीभवन्तु सपदि त्वत्प्रसादात् सुरेश्वरी दिवाचरा रात्रिचरा ये च सन्ध्याचरा अपि शाखाचरा वनचराः कन्दरा शैलचारिणः द्वेष्टारु ये जलचरा गुहाबिलचरा अपि स्मरणादेव ते सर्वे खण्डखण्डा भवन्तु ते सर्पानागा यातु धाना दस्युमायाविनस्तथा हिंसका विदिशो निन्दा कराये कुलदूषकाः मारणोच्चाटनोन्मूल द्वेषमोहनकारकाः कृत्याभिचारकर्तारः कौलविश्वासघातकाः त्वत्प्रसादाज्जगद्धात्री निधनं यान्तु तेऽखिलाः नवग्रहा सतिथयो नक्षत्राणि च राशयः सङ्क्रान्तयोऽब्दामासाश्च ऋतवो द्वे तथायने कलाकाष्ठामुहूर्ताश्च पक्षाहोरात्रयस्तथा मन्वन्तराणि कल्पाश्च युगानि युगसन्धयः देवलाकाः लोकपालाः पितरो वह्नयस्तथा अध्वरा निधयो वेदाः पुराणागमसंहिता एते मया कीर्तिता ये चान्येनानुकीर्तिताः आज्ञया गुह्यकाल्यास्ते मम कुर्वन्तु मङ्गलम् भवन्तु सर्वदा सौम्याः सर्वकालं सुखावहाः आरोग्यं सर्वदा मेस्तु युद्धे चैवापराजयः दुःखहानिः सदैवास्तां विघ्ननाशः पदे पदे अकालमृत्युदारिद्र्यं बन्धनं नृपतेर्भयं गुह्यकाल्याः प्रसादेन न कदापि भवेन्मम सत्त्वेन्द्रियाणि सुस्थानि शान्तिः कुशलमस्तु मे वाञ्छाप्तिर्मनसः सौख्यं कल्याणं सुप्रजास्तथा बलं विक्तं यशः कान्ति वृद्धिर्विद्यामहोदयः दीर्घायुर्प्रधृष्यत्वं वीर्यं सामर्थ्यमेव च विनाशो द्वेषकर्तॄणां कौलिकानां महोन्नतिः जायतां शान्तिपाठेन कुलवर्त्मधृतात्मनां श्रीकालरात्रि देव्यार्पणमस्तु। या देवी सर्वभूतेषु कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। एकवेणी जपाकर्ण पुरा नग्नाखरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यङ्गशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा
वर्धन्मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालीं च विद्युन्मालाविभूषितां दिव्यलोहवज्रखड्ग वामाधूर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोर्ध्वाधः पाणिकां महामेघप्रभां श्यामां तथा च गर्दभारूढां घोरदंष्ट्राकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदनां स्मेराननसरोरुहाम् एवं संचिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रिः श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कपदींसकृपन्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनार्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादौ श्रीं कालरात्रिः ललाटं सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषी मम कटौ पृष्ठे महेशानि कर्णौ शङ्करभामिनी वर्जितानि तु स्थानानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी काली काली महाकाली कालिके पापहारिणी धर्ममोक्षप्रदे देवी गुह्यकाली नमोऽस्तुते संग्रामे विजयं देहि धनं देहि सदा गृहे धर्मकामार्थसम्पत्तिं देहि काली नमोऽस्तुते उल्कामुखी ललज्जिह्वे घोररावे भगप्रिये श्मशानवासिनी प्रेते शवमांसप्रिये नघे अरण्यचारिणी शिवे कुलद्रव्यमयीश्वरी प्रसन्ना भव देवेशी भक्तस्य मम कालिके शुभानि सन्तु कौलानां नश्यन्तु द्वेषकारकाः निन्दाकराक्षयं पान्तु ये च हास्यप्रकुर्वते ये द्विषन्ति जुगुप्सन्ते ये निन्दन्ति हसन्ति ये सूयन्ते च शङ्कन्ते मिथ्येति प्रवदन्ति ये ते डाकिनी मुखे यान्तु सदारसुतबान्धवाः पिबत्वं शोणितं तस्य चामुण्डामासमत्तु च आस्थीनि चर्वयन्त्वस्य योगिनी भैरवी गणाः या निन्दागमतन्त्रादौ या शक्तिषु कुलेषु या कुलमार्गेषु या निन्दा सा निन्दा तव कालिके त्वन्निन्दाकारिणां शास्त्री त्वमेव परमेश्वरी न वेदं न तपोदानं नोपवासादिकं व्रतं चान्द्रायणादिकृच्छं च
न किञ्चित् मानयाम्यहं किन्तु त्वच्चरणाम्भोज सेवां जाने शिवाज्ञया त्वदर्चा कुर्वतो देवी निन्दापि सफला मम राज्यं तस्य प्रतिष्ठा च लक्ष्मीस्तस्य सदा स्थिरा तस्य प्रभुत्वं सामर्थ्यं यस्य त्वं मस्तकोपरि धन्योऽहं कृतकृत्योऽहं सफलं जीवितं मम यस्य त्वच्चरणद्वन्द्वे मनो निविशते सदा दैत्याः विनाशमायान्तु क्षयं यान्तु च दानवाः नश्यन्तु प्रेतकूष्माण्डा राक्षसा असुरास्तथा पिशाचभूतवेतालां क्षेत्रपाला विनायकाः गुह्यकाः घोणकाश्चैव विलीयन्ता सहस्रधा भारुण्डा जम्भकाः स्कान्दाः प्रथमाः पितरस्तथा योगिन्यो मातरश्चापि डाकिन्यः पूतनास्तथा भस्मीभवन्तु सपदि त्वत्प्रसादात् सुरेश्वरी दिवाचरा रात्रिचरा ये च सन्ध्याचरा अपि शाखाचरा वनचराः कन्दरा शैलचारिणः द्वेष्टारु ये जलचरा गुहाबिलचरा अपि स्मरणादेव ते सर्वे खण्डखण्डा भवन्तु ते सर्पानागा यातु धाना दस्युमायाविनस्तथा हिंसका विदिशो निन्दा कराये कुलदूषका मारणोच्चाटनोन्मूल द्वेषमोहनकारकाः कृत्याभिचारकर्तारः कौलविश्वासघातकाः त्वत्प्रसादाज्जगद्धात्री निधनं यान्तु तेऽखिलाः नवग्रहा सतिथयो नक्षत्राणि च राशयः सङ्क्रान्तयोऽब्दामासाश्च ऋतवो द्वे तथायने कलाकाष्ठामुहूर्ताश्च पक्षाहोरात्रयस्तथा मन्वन्तराणि कल्पाश्च युगानि युगसन्धयः देवलाकाः लोकपालाः पितरो वह्नयस्तथा अध्वरा निधयो वेदाः पुराणागमसंहिता एते मया कीर्तिता ये चान्येनानुकीर्तिताः आज्ञया गुह्यकाल्यास्ते मम कुर्वन्तु मङ्गलम् भवन्तु सर्वदा सौम्याः सर्वकालं सुखावहाः आरोग्यं सर्वदा मेस्तु युद्धे चैवापराजयः दुःखहानिः सदैवास्तां विघ्ननाशः पदे पदे अकालमृत्युदारिद्र्यं बन्धनं नृपतेर्भयं गुह्यकाल्याः प्रसादेन न कदापि भवेन्मम सत्त्वेन्द्रियाणि सुस्थानि शान्तिः कुशलमस्तु मे वाञ्छाप्तिर्मनसः सौख्यं कल्याणं सुप्रजास्तथा बलं विक्तं यशः कान्ति वृद्धिर्विद्यामहोदयः दीर्घायुर्प्रधृष्यत्वं वीर्यं सामर्थ्यमेव च विनाशो द्वेषकर्तॄणां कौलिकानां महोन्नतिः
जायतां शान्तिपाठेन कुलवर्त्मधृतात्मनाम् श्रीकालरात्रि देव्यार्पणमस्तु। या देवी सर्वभूतेषु कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यङ्गशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धन्मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालीं च विद्युन्मालाविभूषितां दिव्यलोहवज्रखड्ग वामाधोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोर्ध्वाधः पाणिकां महामेघप्रभां श्यामां तथा च गर्दभारूढां घोरदंष्ट्राकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदनां स्मेराननसरोरुहाम् एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रिः श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कपदींसकृपन्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनार्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादौ श्रीं कालरात्रिः ललाटं सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषी मम कटौ पृष्ठे महेशानि कर्णौ शङ्करभामिनी वर्जितानि तु स्थानानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी काली काली महाकाली कालिके पापहारिणी धर्ममोक्षप्रदे देवी गुह्यकाली नमोऽस्तुते संग्रामे विजयं देहि धनं देहि सदा गृहे धर्मकामार्थसम्पत्तिं देहि काली नमोऽस्तुते उल्कामुखी ललज्जिह्वे घोररावे भगप्रिये श्मशानवासिनी प्रेते शवमांसप्रिये नघे अरण्यचारिणी शिवे कुलद्रव्यमयीश्वरी प्रसन्ना भव देवेशी भक्तस्य मम कालिके शुभानि सन्तु कौलानां नश्यन्तु द्वेषकारकाः निन्दाकराक्षयं पान्तु ये च हास्यप्रकुर्वते ये द्विषन्ति जुगुप्सन्ते ये निन्दन्ति हसन्ति ये सूयन्ते च शङ्कन्ते मिथ्येति प्रवदन्ति ये ते डाकिनी मुखे यान्तु सदारसुतबान्धवाः
पिबत्वं शोणितं तस्य चामुण्डामाशमत्तु च आस्थीनि चर्वयन्त्वस्य योगिनी भैरवी गणा या निन्दागमतन्त्रादौ या शक्तिषु कुलेषु या कुलमार्गेषु या निन्दा सा निन्दा तव कालिके त्वन्निन्दाकारिणां शास्त्री त्वमेव परमेश्वरी न वेदं न तपोदानं नोपवासादिकं व्रतं चान्द्रायणादिकृच्छं च न किञ्चित् मानयाम्यहं किन्तु त्वच्चरणाम्भोज सेवां जाने शिवाज्ञया त्वदर्चा कुर्वतो देवी निन्दापि सफला मम राज्यं तस्य प्रतिष्ठा च लक्ष्मीस्तस्य सदा स्थिरा तस्य प्रभुत्वं सामर्थ्यं यस्य त्वं मस्तकोपरि धन्योऽहं कृतकृत्योऽहं सफलं जीवितं मम यस्य त्वच्चरणद्वन्द्वे मनो निविशते सदा दैत्याः विनाशमायान्तु क्षयं यान्तु च दानवाः नश्यन्तु प्रेतकूष्माण्डा राक्षसा असुरास्तथा पिशाचभूतवेतालां क्षेत्रपाला विनायकाः गुह्यकाः घोणकाश्चैव विलीयन्ता सहस्रधा भारुण्डा जम्भकाः स्कान्दाः प्रथमाः पितरस्तथा योगिन्यो मातरश्चापि डाकिन्यः पूतनास्तथा भस्मीभवन्तु सपदि त्वत्प्रसादात् सुरेश्वरी दिवाचरा रात्रिचरा ये च सन्ध्याचरा अपि शाखाचरा वनचराः कन्दरा शैलचारिणः द्वेष्टारु ये जलचरा गुहाबिलचरा अपि स्मरणादेव ते सर्वे खण्डखण्डा भवन्तु ते सर्पानागा यातु धाना दस्युमायाविनस्तथा हिंसका विदिशो निन्दा करा ये कुलदूषकाः मारणोच्चाटनोन्मूल द्वेषमोहनकारकाः कृत्याभिचारकर्तारः कौलविश्वासघातकाः त्वत्प्रसादाज्जगद्धात्री निधनं यान्तु तेऽखिलाः नवग्रहा सतिथयो नक्षत्राणि च राशयः सङ्क्रान्तयोऽब्दामासाश्च ऋतवो द्वे तथायने कलाकाष्ठामुहूर्ताश्च पक्षाहोरात्रयस्तथा मन्वन्तराणि कल्पाश्च युगानि युगसन्धयः देवलाकाः लोकपालाः पितरो वह्नयस्तथा अध्वरा निधयो वेदाः पुराणागमसंहिता एते मया कीर्तिता ये चान्येनानुकीर्तिताः आज्ञया गुह्यकाल्यास्ते मम कुर्वन्तु मङ्गलं भवन्तु सर्वदा सौम्याः सर्वकालं सुखावहाः आरोग्यं सर्वदा मेस्तु युद्धे चैवापराजयः दुःखहानिः सदैवास्तां विघ्ननाशः पदे पदे अकालमृत्युदारिद्र्यं
बन्धनं नृपतेर्भयं गुह्यकाल्याः प्रसादेन न कदापि भवेन्मम सत्त्वेन्द्रियाणि सुस्थानि शान्तिः कुशलमस्तु मे वाञ्छाप्तिर्मनसः सौख्यं कल्याणं सुप्रजास्तथा बलं विक्तं यशः कान्ति वृद्धिर्विद्या महोदयः दीर्घायुर्प्रधृष्यत्वं वीर्यं सामर्थ्यमेव च विनाशो द्वेषकर्तॄणां कौलिकानां महोन्नतिः जायतां शान्तिपाठेन कुलवर्त्मधृतात्मनां श्रीकालरात्रि देव्यार्पणमस्तु। या देवी सर्वभूतेषु कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यङ्गशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धन्मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालीं च विद्युन्मालाविभूषितां दिव्यलोहवज्रखड्ग वामाधोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोर्ध्वाधः पाणिकां महामेघप्रभां श्यामां तथा च गर्दभारूढां घोरदंष्ट्राकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदनां स्मेराननसरोरुहाम् एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रिः श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कपदींसकृपन्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनार्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादौ श्रीं कालरात्रिः ललाटं सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषी मम कटौ पृष्ठे महेशानि कर्णौ शङ्करभामिनी वर्जितानि तु स्थानानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी काली काली महाकाली कालिके पापहारिणी धर्ममोक्षप्रदे देवी गुह्यकाली नमोऽस्तुते संग्रामे विजयं देहि धनं देहि सदा गृहे धर्मकामार्थसम्पत्तिं देहि काली नमोऽस्तुते उल्कामुखी ललज्जिह्वे घोररावे भगप्रिये श्मशानवासिनी प्रेते शवमांसप्रिये नघे
अरण्यचारिणी शिवे कुलद्रव्यमयीश्वरी प्रसन्ना भव देवेशी भक्तस्य मम कालिके शुभानि सन्तु कौलानां नश्यन्तु द्वेषकारकाः निन्दाकराक्षयं पान्तु ये च हास्यप्रकुर्वते ये द्विषन्ति जुगुप्सन्ते ये निन्दन्ति हसन्ति ये सूयन्ते च शङ्कन्ते मिथ्येति प्रवदन्ति ये ते डाकिनी मुखे यान्तु सदारसुतबान्धवाः पिबत्वं शोणितं तस्य चामुण्डामाशमत्तु च आस्थीनि चर्वयन्त्वस्य योगिनी भैरवीगणाः या निन्दागमतन्त्रादौ या शक्तिषु कुलेषु या कुलमार्गेषु या निन्दा सा निन्दा तव कालिके त्वन्निन्दाकारिणां शास्त्री त्वमेव परमेश्वरी न वेदं न तपोदानं नोपवासादिकं व्रतं चान्द्रायणादिकृच्छं च न किञ्चित् मानयाम्यहं किन्तु त्वच्चरणाम्भोज सेवां जाने शिवाज्ञया त्वदर्चा कुर्वतो देवी निन्दापि सफला मम राज्यं तस्य प्रतिष्ठा च लक्ष्मीस्तस्य सदा स्थिरा तस्य प्रभुत्वं सामर्थ्यं यस्य त्वं मस्तकोपरि धन्योऽहं कृतकृत्योऽहं सफलं जीवितं मम यस्य त्वच्चरणद्वन्द्वे मनो निविशते सदा दैत्याः विनाशमायान्तु क्षयं यान्तु च दानवाः नश्यन्तु प्रेतकूष्माण्डा राक्षसा असुरास्तथा पिशाचभूतवेतालां क्षेत्रपाला विनायकाः गुह्यकाः घोणकाश्चैव विलीयन्ता सहस्रधा भारुण्डा जम्भकाः स्कान्दाः प्रथमाः पितरस्तथा योगिन्यो मातरश्चापि डाकिन्यः पूतनास्तथा भस्मीभवन्तु सपदि त्वत्प्रसादात् सुरेश्वरी दिवाचरा रात्रिचरा ये च सन्ध्याचरा अपि शाखाचरा वनचराः कन्दरा शैलचारिणः द्वेष्टारु ये जलचरा गुहाबिलचरा अपि स्मरणादेव ते सर्वे खण्डखण्डा भवन्तु ते सर्पानागा यातु धाना दस्युमायाविनस्तथा हिंसका विदिशो निन्दा कराये कुलदूषकाः मारणोच्चाटनोन्मूल द्वेषमोहनकारकाः कृत्याभिचारकर्तारः कौलविश्वासघातकाः त्वत्प्रसादाज्जगद्धात्री निधनं यान्तु तेऽखिलाः नवग्रहा सतिथयो नक्षत्राणि च राशयः सङ्क्रान्तयोऽब्दामासाश्च ऋतवो द्वे तथायने कलाकाष्ठामुहूर्ताश्च पक्षाहोरात्रयस्तथा मन्वन्तराणि कल्पाश्च युगानि युगसन्धयः देवलाकाः लोकपालाः पितरो वह्नयस्तथा
अध्वरा निधयो वेदाः पुराणागमसंहिता एते मया कीर्तिता ये चान्येनानुकीर्तिताः आज्ञया गुह्यकाल्यास्ते मम कुर्वन्तु मङ्गलम् भवन्तु सर्वदा सौम्याः सर्वकालं सुखावहाः आरोग्यं सर्वदा मेस्तु युद्धे चैवापराजयः दुःखहानिः सदैवास्तां विघ्ननाशः पदे पदे अकालमृत्युदारिद्र्यं बन्धनं नृपतेर्भयं गुह्यकाल्याः प्रसादेन न कदापि भवेन्मम सत्त्वेन्द्रियाणि सुस्थानि शान्तिः कुशलमस्तु मे वाञ्छाप्तिर्मनसः सौख्यं कल्याणं सुप्रजास्तथा बलं विक्तं यशः कान्ति वृद्धिर्विद्या महोदयः दीर्घायुर्प्रधृष्यत्वं वीर्यं सामर्थ्यमेव च विनाशो द्वेषकर्तॄणां कौलिकानां महोन्नतिः जायतां शान्तिपाठेन कुलवर्त्मधृतात्मनां श्रीकालरात्रि देव्यार्पणमस्तु। या देवी सर्वभूतेषु कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। एकवेणी जपाकर्ण पुरानग्नाखरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यङ्गशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धन्मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालीं च विद्युन्मालाविभूषितां दिव्यलोहवज्रखड्ग वामाधोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोर्ध्वाधः पाणिकां महामेघप्रभां श्यामां तथा च गर्दभारूढां घोरदंष्ट्राकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदनां स्मेराननसरोरुहाम् एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रिः श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कपदींसकृपन्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनार्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादौ श्रीं कालरात्रिः ललाटं सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषी मम कटौ पृष्ठे महेशानि कर्णौ शङ्करभामिनी वर्जितानि तु स्थानानि यानि च कवचेन हि तानि सर्वाणि मे देवी
सततं पातु स्तम्भिनी। काली काली महाकाली कालिके पापहारिणी धर्म मोक्ष प्रदे देवी गुह्यकाली नमोस्तुते। संग्रामे विजयं देहि धनं देहि सदा गृहे धर्म कामार्थ संपत्तिं देहि काली नमोस्तुते। उल्कामुखी ललज्जिह्वे घोररावे भगप्रिये श्मशानवासिनी प्रेते शवमांसप्रिये नघे अरण्यचारिणी शिवे कुलद्रव्यमयीश्वरी प्रसन्ना भव देवेशी भक्तस्य मम कालिके। शुभानि सन्तु कौलानां नश्यन्तु द्वेषकारकाः निन्दाकराक्षयं पान्तु ये च हास्यप्रकुर्वते। ये द्विषन्ति जुगुप्सन्ते ये निन्दन्ति हसन्ति ये सूयन्ते च शङ्कन्ते मिथ्येति प्रवदन्ति ये ते डाकिनी मुखे यान्तु सदारसुतबान्धवाः। पिबत्वं शोणितं तस्य चामुण्डामाशमत्तु च आस्थीनि चर्वयन्त्वस्य योगिनी भैरवी गणाः। या निन्दागमतन्त्रादौ या शक्तिषु कुलेषु या कुलमार्गेषु या निन्दा सा निन्दा तव कालिके। त्वन्निन्दाकारिणां शास्त्री त्वमेव परमेश्वरी। न वेदं न तपोदानं नोपवासादिकं व्रतं चान्द्रायणादिकृच्छं च न किञ्चित् मानयाम्यहम्। किन्तु त्वच्चरणाम्भोज सेवां जाने शिवाज्ञया। त्वदर्चा कुर्वतो देवी निन्दापि सफला मम। राज्यं तस्य प्रतिष्ठा च लक्ष्मीस्तस्य सदा स्थिरा। तस्य प्रभुत्वं सामर्थ्यं यस्य त्वं मस्तकोपरि। धन्योऽहं कृतकृत्योऽहं सफलं जीवितं मम। यस्य त्वच्चरणद्वन्द्वे मनो निविशते सदा। दैत्याः विनाशमायान्तु क्षयं यान्तु च दानवाः। नश्यन्तु प्रेतकूष्माण्डा राक्षसा असुरास्तथा। पिशाचभूतवेतालां क्षेत्रपाला विनायकाः गुह्यकाः घोणकाश्चैव विलीयन्ता सहस्रधा। भारुण्डा जम्भकाः स्कान्दाः प्रथमाः पितरस्तथा। योगिन्यो मातरश्चापि डाकिन्यः पूतनास्तथा। भस्मीभवन्तु सपदि त्वत्प्रसादात् सुरेश्वरी। दिवाचरा रात्रिचरा ये च सन्ध्याचरा अपि। शाखाचरा वनचराः कन्दरा शैलचारिणः। द्वेष्टारु ये जलचरा गुहाबिलचरा अपि। स्मरणादेव ते सर्वे खण्डखण्डा भवन्तु ते। सर्पानागा यातु धाना दस्युमायाविनस्तथा। हिंसका विदिशो निन्दा कराये कुलदूषकाः। मारणोच्चाटनोन्मूल द्वेषमोहनकारकाः। कृत्याभिचारकर्तारः
कौलविश्वासघातकाः त्वत्प्रसादाज्जगद्धात्री निधनं यान्तु तेऽखिलाः नवग्रहा सतिथयो नक्षत्राणि च राशयः सङ्क्रान्तयोऽब्दामासाश्च ऋतवो द्वे तथायने कलाकाष्ठामुहूर्ताश्च पक्षाहोरात्रयस्तथा मन्वन्तराणि कल्पाश्च युगानि युगसन्धयः देवलाकाः लोकपालाः पितरो वह्नयस्तथा अध्वरा निधयो वेदाः पुराणागमसंहिता एते मया कीर्तिता ये चान्येनानुकीर्तिताः आज्ञया गुह्यकाल्यास्ते मम कुर्वन्तु मङ्गलम् भवन्तु सर्वदा सौम्याः सर्वकालं सुखावहाः आरोग्यं सर्वदा मेस्तु युद्धे चैवापराजयः दुःखहानिः सदैवास्तां विघ्ननाशः पदे पदे अकालमृत्युदारिद्र्यं बन्धनं नृपतेर्भयं गुह्यकाल्याः प्रसादेन न कदापि भवेन्मम सत्त्वेन्द्रियाणि सुस्थानि शान्तिः कुशलमस्तु मे वाञ्छाप्तिर्मनसः सौख्यं कल्याणं सुप्रजास्तथा बलं विक्तं यशः कान्ति वृद्धिर्विद्यामहोदयः दीर्घायुर्प्रधृष्यत्वं वीर्यं सामर्थ्यमेव च विनाशो द्वेषकर्तॄणां कौलिकानां महोन्नतिः जायतां शान्तिपाठेन कुलवर्त्मधृतात्मनां श्रीकालरात्रि देव्यार्पणमस्तु। या देवी सर्वभूतेषु कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। एकवेणी जपाकर्ण पुरानग्नाखरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यङ्गशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धन्मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालीं च विद्युन्मालाविभूषितां दिव्यलोहवज्रखड्ग वामाधोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोर्ध्वाधः पाणिकां महामेघप्रभां श्यामां तथा च गर्दभारूढां घोरदंष्ट्राकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदनां स्मेराननसरोरुहाम् एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रिः श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कपदींसकृपन्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनार्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी
कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीं कालरात्रिः। ललाटं सततं पातु दुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषी मम। कटौ पृष्ठे महेशानि कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानानि यानि च कवचेन हि। तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। काली काली महाकाली कालिके पापहारिणी। धर्ममोक्षप्रदे देवी गुह्यकाली नमोऽस्तुते। संग्रामे विजयं देहि धनं देहि सदा गृहे। धर्मकामार्थसम्पत्तिं देहि काली नमोऽस्तुते। उल्कामुखी ललज्जिह्वे घोररावे भगप्रिये। श्मशानवासिनी प्रेते शवमांसप्रिये नघे। अरण्यचारिणी शिवे कुलद्रव्यमयीश्वरी। प्रसन्ना भव देवेशी भक्तस्य मम कालिके। शुभानि सन्तु कौलानां नश्यन्तु द्वेषकारकाः। निन्दाकराक्षयं पान्तु ये च हास्यप्रकुर्वते। ये द्विषन्ति जुगुप्सन्ते ये निन्दन्ति हसन्ति ये सूयन्ते च शङ्कन्ते मिथ्येति प्रवदन्ति ये। ते डाकिनी मुखे यान्तु सदारसुतबान्धवाः। पिबत्वं शोणितं तस्य चामुण्डामाशमत्तु च। आस्थीनि चर्वयन्त्वस्य योगिनी भैरवी गणाः। या निन्दागमतन्त्रादौ या शक्तिषु कुलेषु या। कुलमार्गेषु या निन्दा सा निन्दा तव कालिके। त्वन्निन्दाकारिणां शास्त्री त्वमेव परमेश्वरी। न वेदं न तपोदानं नोपवासादिकं व्रतं। चान्द्रायणादिकृच्छं च न किञ्चित् मानयाम्यहम्। किन्तु त्वच्चरणाम्भोज सेवां जाने शिवाज्ञया। त्वदर्चा कुर्वतो देवी निन्दापि सफला मम। राज्यं तस्य प्रतिष्ठा च लक्ष्मीस्तस्य सदा स्थिरा। तस्य प्रभुत्वं सामर्थ्यं यस्य त्वं मस्तकोपरि। धन्योऽहं कृतकृत्योऽहं सफलं जीवितं मम। यस्य त्वच्चरणद्वन्द्वे मनो निविशते सदा। दैत्याः विनाशमायान्तु क्षयं यान्तु च दानवाः। नश्यन्तु प्रेतकूष्माण्डा राक्षसा असुरास्तथा। पिशाचभूतवेतालां क्षेत्रपाला विनायकाः। गुह्यकाः घोणकाश्चैव विलीयन्ता सहस्रधा। भारुण्डा जम्भकाः स्कान्दाः प्रथमाः पितरस्तथा। योगिन्यो मातरश्चापि डाकिन्यः पूतनास्तथा। भस्मीभवन्तु सपदि त्वत्प्रसादात् सुरेश्वरी। दिवाचरा रात्रिचरा
ये च सन्ध्याचरा अपि शाखाचरा वनचराः कन्दरा शैलचारिणः द्वेष्टारो ये जलचरा गुहाबिलचरा अपि स्मरणादेव ते सर्वे खण्डखण्डा भवन्तु ते सर्पानागा यातुधाना दस्युमायाविनस्तथा हिंसका विदिशो निन्दा कराये कुलदूषकाः मारणोच्चाटनोन्मूलो द्वेषमोहनकारकाः कृत्याभिचारकर्तारः कौलविश्वासघातकाः त्वत्प्रसादाज्जगद्धात्री निधनं यान्तु तेऽखिलाः नवग्रहा सतिथयो नक्षत्राणि च राशयः सङ्क्रान्तयोऽब्दामासाश्च ऋतवो द्वे तथायने कलाकाष्ठामुहूर्ताश्च पक्षाहोरात्रयस्तथा मन्वन्तराणि कल्पाश्च युगानि युगसन्धयः देवलाकाः लोकपालाः पितरो वह्नयस्तथा अध्वरा निधयो वेदाः पुराणागमसंहिता एते मया कीर्तिता ये चान्येनानुकीर्तिताः आज्ञया गुह्यकाल्यास्ते मम कुर्वन्तु मङ्गलम् भवन्तु सर्वदा सौम्याः सर्वकालं सुखावहाः आरोग्यं सर्वदा मेस्तु युद्धे चैवापराजयः दुःखहानिः सदैवास्तां विघ्ननाशः पदे पदे अकालमृत्युदारिद्र्यं बन्धनं नृपतेर्भयं गुह्यकाल्याः प्रसादेन न कदापि भवेन्मम सत्त्वेन्द्रियाणि सुस्थानि शान्तिः कुशलमस्तु मे वाञ्छाप्तिर्मनसः सौख्यं कल्याणं सुप्रजास्तथा बलं विक्तं यशः कान्ति वृद्धिर्विद्यामहोदयः दीर्घायुर्प्रधृष्यत्वं वीर्यं सामर्थ्यमेव च विनाशो द्वेषकर्तॄणां कौलिकानां महोन्नतिः जायतां शान्तिपाठेन कुलवर्त्मधृतात्मनां श्रीकालरात्रि देव्यार्पणमस्तु। या देवी सर्वभूतेषु कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। एकवेणी जपाकर्ण पुरा नग्नाखरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यङ्गशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वरधन्मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालीं च विद्युन्मालाविभूषितां दिव्यलोहवज्रखड्ग वामाधोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोर्ध्वाधः पाणिकां महामेघप्रभां श्यामां तथा च गर्दभारूढां घोरदंष्ट्राकरालास्यां पीनोन्नतपयोधरां
सुखप्रसन्नवदनां स्मेराननसरोरुहाम् एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रिः श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कपदींसकृपन्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनार्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा ॐ क्लीं मे हृदयं पातु पादौ श्रीं कालरात्रिः ललाटं सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषी मम कटौ पृष्ठे महेशानि कर्णौ शङ्करभामिनी वर्जितानि तु स्थानानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी काली काली महाकाली कालिके पापहारिणी धर्ममोक्षप्रदे देवी गुह्यकाली नमोऽस्तुते संग्रामे विजयं देहि धनं देहि सदा गृहे धर्मकामार्थसम्पत्तिं देहि काली नमोऽस्तुते उल्कामुखी ललज्जिह्वे घोररावे भगप्रिये श्मशानवासिनी प्रेते शवमांसप्रिये नघे अरण्यचारिणी शिवे कुलद्रव्यमयीश्वरी प्रसन्ना भव देवेशी भक्तस्य मम कालिके शुभानि सन्तु कौलानां नश्यन्तु द्वेषकारकाः निन्दाकराक्षयं पान्तु ये च हास्यप्रकुर्वते ये द्विषन्ति जुगुप्सन्ते ये निन्दन्ति हसन्ति ये सूयन्ते च शङ्कन्ते मिथ्येति प्रवदन्ति ये ते डाकिनी मुखे यान्तु सदारसुतबान्धवाः पिबत्वं शोणितं तस्य चामुण्डामासमत्तु च आस्थीनि चर्वयन्त्वस्य योगिनी भैरवी गणाः या निन्दागमतन्त्रादौ या शक्तिषु कुलेषु या कुलमार्गेषु या निन्दा सा निन्दा तव कालिके त्वन्निन्दाकारिणां शास्त्री त्वमेव परमेश्वरी न वेदं न तपोदानं नोपवासादिकं व्रतं चान्द्रायणादिकृच्छं च न किञ्चित् मानयाम्यहं किन्तु त्वच्चरणाम्भोज सेवां जाने शिवाज्ञया त्वदर्चा कुर्वतो देवी निन्दापि सफला मम राज्यं तस्य प्रतिष्ठा च लक्ष्मीस्तस्य सदा स्थिरा तस्य प्रभुत्वं सामर्थ्यं यस्य त्वं मस्तकोपरि धन्योऽहं कृतकृत्योऽहं सफलं जीवितं मम यस्य त्वच्चरणद्वन्द्वे मनो निविशते सदा दैत्याः विनाशमायान्तु
क्षयं यान्तु च दानवाः नश्यन्तु प्रेतकूष्माण्डा राक्षसा असुरास्तथा पिशाचभूतवेतालां क्षेत्रपाला विनायकाः गुह्यकाः घोणकाश्चैव विलीयन्ता सहस्रधा भारुण्डा जम्भकाः स्कान्दाः प्रथमाः पितरस्तथा योगिन्यो मातरश्चापि डाकिन्यः पूतनास्तथा भस्मीभवन्तु सपदि त्वत्प्रसादात् सुरेश्वरी दिवाचरा रात्रिचरा ये च सन्ध्याचरा अपि शाखाचरा वनचराः कन्दरा शैलचारिणः द्वेष्टारु ये जलचरा गुहाबिलचरा अपि स्मरणादेव ते सर्वे खण्डखण्डा भवन्तु ते सर्पानागा यातु धाना दस्युमायाविनस्तथा हिंसका विदिशो निन्दा कराये कुलदूषकाः मारणोच्चाटनोन्मूल द्वेषमोहनकारकाः कृत्याभिचारकर्तारः कौलविश्वासघातकाः त्वत्प्रसादाज्जगद्धात्री निधनं यान्तु तेऽखिलाः नवग्रहा सतिथयो नक्षत्राणि च राशयः सङ्क्रान्तयोऽब्दामासाश्च ऋतवो द्वे तथायने कलाकाष्ठामुहूर्ताश्च पक्षाहोरात्रयस्तथा मन्वन्तराणि कल्पाश्च युगानि युगसन्धयः देवलाकाः लोकपालाः पितरो वह्नयस्तथा अध्वरा निधयो वेदाः पुराणागमसंहिता एते मया कीर्तिता ये चान्येनानुकीर्तिताः आज्ञया गुह्यकाल्यास्ते मम कुर्वन्तु मङ्गलम् भवन्तु सर्वदा सौम्याः सर्वकालं सुखावहाः आरोग्यं सर्वदा मेस्तु युद्धे चैवापराजयः दुःखहानिः सदैवास्तां विघ्ननाशः पदे पदे अकालमृत्युदारिद्र्यं बन्धनं नृपतेर्भयं गुह्यकाल्याः प्रसादेन न कदापि भवेन्मम सत्त्वेन्द्रियाणि सुस्थानि शान्तिः कुशलमस्तु मे वाञ्छाप्तिर्मनसः सौख्यं कल्याणं सुप्रजास्तथा बलं विक्तं यशः कान्ति वृद्धिर्विद्यामहोदयः दीर्घायुर्प्रधृष्यत्वं वीर्यं सामर्थ्यमेव च विनाशो द्वेषकर्तॄणां कौलिकानां महोन्नतिः जायतां शान्तिपाठेन कुलवर्त्मधृतात्मनां श्रीकालरात्रि देव्यार्पणमस्तु।